18 سٲری کَرن تیار 18۔ دوٚپ اَتھ پٮ۪ٹھ تھٲیِو تیار تھوٚو کٔرِتھ سٲری ترٛاوو یِمن تۄہہِ۔ वहाँ ऑल आउट लगा देना यहाँ। क्या ऑल आउट लगा? اَتہِ بیٛاکھ زیُن، اکھ آسہِ اکھ روزِ برٛہمن روٗپس منٛز، بیٛاکھ روزِ یجمن روٗپس منٛز، تہٕ اکھ زیُن ترٛایہِ أمِس۔ ॐ यज्ञोपवेतं परमं تھوٚد گوٚژھُن ترٛاوُن زیُن تہٕ زنٛگہِ روٗزِتھ تٔمِس यज्ञोपवीतां परममे पवित्रां प्रजापतिर्यात् सहजमे पुरस्तात् आयुष्यमग्र्यां प्रतिमुञ्च शुभ्रां यज्ञोपवीतां बलमस्तु तेजः। اَتھ گوٚو وۄنۍ بالٹیٖنَس منٛز تھوٚومُت دۄد ترٛوومُت، چکر کَلمہِ ہٮ۪نٛگا کُن یا اگر نٔرۍ پَژھو۔ یا لۄکُٹ بالٹیٖن اگر چھُے نا دۄد چھُنہ پَتہٕ۔ یہِ چھِ گژھان شکل تَوَے۔ زَن کٔرِو تُہۍ دۄنوٕنی اَتھو سۭتۍ ڈوٗنیو سۭتۍ سُپرش کَتھ میٖر کృష్ణ شرسے گۄڈنیُک کَلَس دٔچھنی اَتھٕ تیلہٕ ٹوٗنٛڈ سکلم چھمسے نما مُکھے क्या कर रहे हो? अगर आप ये यूट्यूब पर डालोगे, घर दिखाना जरूरी है। अरे मेन में मैंने सोचा 10,000 कालोका देवी तुम विष्णु। विष्णुना तथा त्वं चिदाय मां देवे पवित्रं कुरु चासनम्। शंकर भगवान से ध्यान के नमस्कार करते। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वरोगशान्तये विक्रेतासिद्ध्यर्थं पूजितो यः सुरयपि सर्वं तस्मै गुणनाधिपते नमः। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदानन्दं हृदयारविन्दे भवं भवानी सहितं नमामि। सर्वमङ्गलमङ्गले शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते। महाबले महाकाये महाभय विनाशिनी त्राहि मां शत्रूणां भयवर्धिनी सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्यम् अस्मद्वैरी विनाशनम्। गुरुब्रह्मा गुरुविष्णु गुरु साक्षात् महेश्वरः गुरुर्देवः सर्वं तस्मै श्री गुरुवे नमः। श्री गुरुवे नमः, परम गुरुवे नमः, परमश्री गुरुवे नमः, परमाचार्याय नमः, आदि सिद्धिभ्यो नमः। दोनों अथन हंदो हिंदू सी स्पर्श करूँ या अंगन्यास करूँ, स्पर्श करूँ या जय दीवान। रुद्रो अग्नौ हृदयाय नमः, हृदय स्पर्श। यप्सूर्योषधीषु शिरसि स्वाहा कलश। वनस्पतिषु शिखाय वषट्। रुद्रो विश्वाभवनावेश कवचाय हुं वट्। तस्मै रुद्राय नेत्राणामौषट् छन्दः। भूवस्तु देवा अस्त्राय फट्। पश्चिमी तरफ तीर्थ छाती। अब सर्पं देवता देवता भविष्यता देवता धूकर्तारा तेन शंकु शिवाधिया। प्राणायाम। वह तुम ब्रो कन पाक अमि मज अमि जीव तीर्थेयसनियं तीर्थमेव सम्मानानां भौजिमानां शंसवारुषु धृते प्राणमार्तिष रक्षाणो ब्राह्मणस्पति। मंगल पवित्र धारण करूँ पवित्र अगर पवित्र आसे तो धर्म जना सह गो अनामिका उंगली गई सौ उंगली सारी को वक्त उंगली तथ अनामिका उंगली तथ को पवित्र धारण उसो पवित्रमसि शतधारम वसूनां पवित्रमसि सहस्रधारम ऐष्मा वा प्रजया संसृजानि रायस्पोषेण भोला भवन्ति। वह मन क्या बनो तमिस लागे लड़की ध्यान किया आत्मने परशुरामाय नारायणाय आधार शक्ति स्वप्रकाशो महाजीवा सर्वस्मिरापः प्रसीदोदीपूयं परिकल्पता। वनस्पतिरसोदित्तमा आहारो सर्वदेवानां भूपूयं प्रतिग्रेषता। थालस में अर्घ कोश लगा। नमो धर्म निदानाय नमः स्वकृताक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो बहुत शरणं प्रपद्ये आत्मनि नारायणाय आधार शक्ति भूतदीप संकल्पा ओम तत्सत् ब्रह्म अधिकावत्सौवद्य प्रवेदीश्वराय शांतराय। महास्पति नारायणाय फाल्गुनी शक्तिसहिताय चक्रिणी प्रियासहिताय गोविंदाय दुर्गाय त्र्यंबकाय वरुणाय पुरुषाय अग्निशाता दिव्या तत्र देवताभ्या भगवती भवाय देवाय उग्राय देव भीमाय देवाय ईशानाय देवाय ईश्वराय देवाय महादेवाय पार्वती सहिताय परमेश्वराय देवीपुत्र वक्रनाथाय कालरात्रि तालरात्रि रागिरात्रि शिवरात्रि महाशिवरात्रि नागदेवताभ्या धूप दीप संकल्पात् सिद्धिरस्तु। धूपो नमः दीपो नमः अपसरी खोबुर थोन नमः चित्तया प्रीतिरो रुद्राय कांतारपति नमः। ओम तत्सद्ब्रह्मरितावतथवद्भिः फाल्गुनमासे कृष्णपक्षे त्रयोदशां रविवासरान्तराहं तर्पण करांशु देश देवांशु पितामहे पितामहे समस्त माता पितृभ्या द्वादशदैवतेभ्यः पितृभ्यः धूपस्वदा वाहन रावण धूपस्वदा दीपस्वदा। इसको कितना बड़ा किया बेचारे वो। महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ओम तत्ब्रह्म अतितावतिथवद्ये फाल्गुनमासे महापर्वणि पवित्रशान्तं भूवासराणितायां भगवता भुवस्दिवस शरस्दिवस बृहस्पतिदिवस मुग्रस्दिवस भीमस्दिवस ईशानदिवस महादेवस पार्वती सहित परमेश्वर देवी पुत्र वटकनाथ कालरात्र्या तालरात्र्या शिवरात्र्या शिवरात्रि देवतानां अर्चां अहं करिष्ये। आय देवाय भगवती भवाय देवाय शर्वाय देवाय उग्राय देवाय पशुपति देवाय रुद्राय देवाय भीमाय देवाय ईशानाय देवाय ईश्वराय देवाय महादेवाय पार्वती सहिताय परमेश्वराय देवी पुत्र वटकुनाथाय कालरात्रि कालरात्रि समशिवरात्रि देवतार्या युष्मान पूजयामि। ओम पूजये। दर्ज लक्ष्मी अथस मंजी नो ये तुमर फलन फिकर पे छकन तो नो तुमर फलन अथस मंजी भगवंतं भवं देवं शर्वं देवं रुद्रं देवं पुष्पतं देवं उग्रं देवं भीमं देवं ईशानं देवं ईश्वरं देवं महादेवं पार्वतीसहितं परमेश्वरं देवीपुत्र वटकनाथं कालरात्रि कालरात्रिं शिवरात्रिं समशिवरात्रि देवता आवाहिष्यामि आवाहयामि। तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। इत्याहुविद्वाय त्रिसमुच्चारि तत्त्वध्वंसाचन्तये देवमातुः।